कारणस्य कारणम् कमलापुर नामकः कश्चन अग्रहारः आसीत् तस्मिन् अग्रहारे धनञ्जयः नाम कश्चन महाधनिकः आसीत् तस्य सुविशाला सुसमृद्धा कृषिभूमिः आसीत् तस्य अद्वितीयपुत्री रुक्मिणी रुक्मिणी यदा प्राप्तवयस्का जाता तदा धरञ्जयः तस्याः कृते परान्वेषणं आरब्धवान् शास्त्रक काव्य आदिषु कृतपरिश्रमः सुन्दरः युवकः एव ममजा माता भवेत विवाहानन्तरम् सः मद्गृहे एव निवसियत इति इच्छति स्म धनञ्जयः धनञ्जयः याद्रुषं इच्छति ताद्रुषाः मित्राः युवकाः आसन् परन्तु तेषु कोपि चिरावासं न अथ कदाचित् रुक्मिणी मात्रा सह बन्धुगृहस्य गतवती तत्र सः यद्यपि धनिकः न आसीत् तथापि उत्तमा लौकिकज्ञानी अस्ति इति सर्वे वदन्ति स्म रुक्मिण्याः माता ज्ञातवती यत् रुक्मिणी श्रीकान्तम् इच्छति इति इतेन यद्यपि सा संतुष्टा तथापि जामाता मद्गृहे एव चिरकालं वसेत् इत्येतं पत्युः आशयं स्मृत्वा खिन्ना जाता तथापि एकवारं प्रयत्नं करोमि इति चिन्तयन्ती सा श्रीकान्तं पृष्टवती वत्स भवतः विद्याभ्यासः समाप्तः खलु करणीयम् इति चिन्तितवान् तदा श्रीकान्तः उक्तवान् मम पित्रार्जिता लघुभूमिः अस्ति तस्मात् यावत् प्राप्यते तावत् कुटुम्बपोषणाय न अलम् अतः अधिकसम्पादनस्य अत्र सर्वे माम् गुरुकुलम् चालयतु इति वदन्तः सन्ति अहमपि तथैव चिन्तयन् अस्मि इति तत् उत्तरं श्रुत्वा रुक्मिण्याः माता खेदेन उक्तवती अहं भवतः दूरबन्धुः इत्येतं विषयं तु भवान् जानाति एव यदि भवतः गृहजनाः अङ्गीकुर्वन्ति तर्हि भवन्तं जामातृरूपेण स्वीकर्तुम् अहम् इच्छामि मम तदा श्रीकान्तः हसन् आम् रुक्मिणीम् अहम् दृष्टवान् अस्मि किन्तु यः चिरकालम् स्वगृहे वसेत् तादृशम् जामातरम् एव इच्छति खलु तस्याः पिता इत्युक्तवान् एवम् मासः अतीतः श्रीकान्तात् ऋते अन्यम् न वृणोमि इति सदृढम् वदन्त्याः रुक्मिण्याः कारणतः पत्न्याः अनुरोधेन कारणतः च धनञ्जयः परन्तु तस्य मनसि श्रीकान्तस्य अपमाननम् जनानाम् पुरतः करणीयम् इति अन्तः कोपः तु आसीत् एव

जनाः मम जामातरम् उत्तमं विवेकिनं च वदन्ति परन्तु तस्य विषयं किमपि अहम् न जानामि इदानीं भवतां पुरतः अहम् तत् ज्ञातुम् इच्छामि इत्युक्त्वा श्रीकान्तं पश्यन् भवान् महाविद्यावान् अतः मम एकः प्रश्नः अस्ति कदाचित् आकाशे समूहरूपेण डयमानानां बकानां मुखात् मधुरसङ्गीतम् श्रूयते खलु तत् कथम् सः तु वसन्तऋतौ निम्ब तिन्त्रिणी वृक्षादयः पल्लविताः भवन्ति तस्य कारणं जानाति वा भवान् इति पृष्टवान् धनञ्जयः सः अपि प्रकृतिमातुः प्रसादः एव इत्युक्तवान् श्रीकान्तः

सः अपि मम प्रश्नानां समीचीनम् उत्तरं दद्यात् परन्तु भवान् योग्यानि उत्तराणि दातुं न शक्तवान् इति तु आश्चर्यस्य बकानाम् सुश्राव्यसङ्गीतस्य कारणं तेषां दीर्घः कण्ठः वसन्तऋतौ निम्ब वृक्षादयः पल्लविताः भवन्ति यत् तस्य कारणं तु भूमौ गभीरतया प्रसृतानि तेषां मूलानि एव वृक्षाणाम् प्रकाण्डस्य ग्रन्थीनाम् कारणं तु धेनवः ताः धेनवः प्रतिदिनं तत्र स्वशृङ्गैः खण्डूयन्ते एतादृशानि सरलानि कारणानि सन्ति चेदपि सर्वेषां प्रश्नानां कृते अपि प्रकृतिरेव कारणम् इत्येतद् भवतः उत्तरम् आश्चर्यजनकम् अस्ति इति यदि अत्र स्थिताः सर्वे ज्येष्ठाः अनुमन्यन्ते तर्हि अहम् मम श्वशुरेण सह किञ्चित् निस्सङ्कोचम् वार्तालापं कर्तुम् इच्छामि इति विनयेन उक्तवान् श्रीकान्तः सर्वेपि अस्तु इति उक्तवन्तः तदा श्रीकान्तः मण्डूकानां बेक् बेक् शब्दोच्चारणस्य कारणं किं तेषां दीर्घकण्ठः एव